रुद्रहृदयोपनिषत्। यद् ब्रह्मा रुद्रहृदया महाविद्या प्रकाशितं तद् ब्रह्म मात्रावस्थान पदवी मधुना बदे। ॐ सहना भवतु सहनौ भुनक्तु सहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। हरे ॐ हृदयं कुण्डले भस्मा रुद्राक्षगणदर्शनं तारसारं महावाक्यं पञ्चब्रह्माग्निहोत्रकं प्रणम्य शिरसा पादौ शुको व्याचमुवाचः। को देवः सर्वदेवेषु कस्मिन् देवाश्च सर्वशः कस्य शुश्रूषणां नित्यं प्रेता देवा भवन्ति मे। तस्य तद्वचनं श्रुत्वा प्रत्युवाच पिता शुकं सर्वदेवात्मको रुद्रः सर्वे देवाः शिवात्मकः। रुद्रस्य दक्षिणे पार्श्वे रविर्ब्रह्मा त्रयोग्नयः वामपार्श्वे उमादेवे विष्णु सोमोऽपि ते त्रयः। या उमा सा स्वयं विष्णुर् यो विष्णुः स हि चन्द्रमः। ये नमस्यन्ते गोविन्दं ते नमस्यन्ते शङ्करं। येऽर्चयन्ते हरिं भक्त्या तेऽर्चयन्ते वृषध्वजं। ये द्विषन्ते विरूपाक्षं ते द्विषन्ते जनार्दनं। ये रुद्रं नाभिजानन्ते ते न जानन्ति केशवं। रुद्रात् प्रवर्तते बीजं बीजयोनिर्जनार्दनः। यो रुद्रः स स्वयं ब्रह्मा यो ब्रह्मा च हुताशनः। ब्रह्म विष्णुमयो रुद्र अग्ने सोमात्मकं जगत् पुल्लिङ्गं सर्वमेशानं स्त्रीलिङ्गं भगवत्युमा। उमा रुद्रात्मिकाः सर्वाः ग्रजः स्थावर जङ्गमः। व्यक्तं सर्वमुमारूपामव्यक्तं तु महेश्वरम्। उमा शङ्कर योगो यः स योगो विष्णुरुच्यते। यस्तु तस्मै नमस्कारं कुर्याद्भक्ते समन्वितः। आत्मानं परमात्मानमन्तरात्मानमेव च ज्ञात्वा त्रिविधमात्मानं परमात्मानमाश्रयेत्। अन्तरात्मा भवेद् ब्रह्मा परमात्मा महेश्वरः। सर्वेषामेव भूतानां विष्णुरात्मा सनातनः। अस्य त्रैलोक्यवृक्षस्य भूमौ वितपः शाखिनः। अग्रं मध्यं तथा मूलं विष्णु ब्रह्मा महेश्वरः। कार्यं विष्णुः क्रिया ब्रह्मा कारणं तु महेश्वरः। प्रयोजनार्थं रुद्रेण मूर्तिरेका त्रिधा कृता। धर्मो रुद्रो जगद्विष्णु सर्वज्ञानं पितामहः। श्रीरुद्र रुद्र रुद्रेति यस्तं ब्रूयाद्विचक्षणः। कीर्तनात् सर्वदेवस्य सर्वपापैः प्रमुच्यते। रुद्रो नर उमानारे तस्मै तस्यै नमो नमः। रुद्र ब्रह्मा उमावाणी तस्मै तस्यै नमो नमः।
रुद्र विष्णुरुमा लक्ष्मीश तस्मै तस्यै नमो नमः। रुद्र सूर्य उमा छाया तस्मै तस्यै नमो नमः। रुद्र सोम उमा तारा तस्मै तस्यै नमो नमः। रुद्र दिवा उमा रात्रिस् तस्मै तस्यै नमो नमः। रुद्र यज्ञ उमा वेदिस् तस्मै तस्यै नमो नमः। रुद्र वन्नेरुमा स्वाहा तस्मै तस्यै नमो नमः। रुद्र वेद उमा शास्तम तस्मै तस्यै नमो नमः। रुद्र वृक्ष उमा वल्ले तस्मै तस्यै नमो नमः। रुद्र गंध उमा पुष्पम तस्मै तस्यै नमो नमः। रुद्रोर्थ अक्षर चोमा तस्मै तस्यै नमो नमः। रुद्र लिंगमुमा पीठम तस्मै तस्यै नमो नमः। सर्वदेवात्मकं रुद्रं नमस्कुर्यात् पृथक् पृथक् एभिर्मन्त्रपदैरेव नमस्यामेश पार्वते। यत्र यत्र भवेत् सार्धमिमं मन्त्रमुदीरयेत्। ब्रह्म जलमध्ये तु सर्वपापैः प्रमुच्यते। सर्वाधिष्ठानमद्वन्द्वं परं ब्रह्म सनातनं सच्चिदानन्दरूपं तद्वाङ्मनसगोचरं। तस्मिन् सुविदिते सर्वं विज्ञातं स्यादिदं शुका। तदात्मकत्वात् सर्वस्य तस्माद् भिन्नं न हि क्वचित्। द्वे विद्ये वेदितव्येः परा चैवापरा च ते। तत्रापरा तु विद्येषा ऋग्वेदो यजुरेव च। सामवेदस्तथाथर्वा वेदः शिक्षा मुनीश्वरः। कल्पो व्याकरणं चैव निरुक्तं छन्द एव च। ज्योतिषं च यथा नात्मा विषया अपि बुद्धयः। अथैषा परमा विद्या ययात्मा परमाक्षरं। यत्तदृश्यमग्राह्य मगोत्रं रूपवर्जितम्। अचक्षुः श्रोत्रमत्यर्थं तदपाणिपदं तथा। नित्यं विभुं सर्वगतं सुसूक्ष्मं च तदव्ययां। तद्भूतयोनिं पश्यन्ति धीरा आत्मानमात्मने। यः सर्वज्ञः सर्वविद्यो यस्य ज्ञानमयं तपः। तस्मादत्रान्न रूपेण जायते जगदाबले। सत्यवद्भाति तत्सर्वं रज्जु सर्पावदास्थितं। तदेतदक्षरं सत्यं तद्विज्ञाय विमोच्यते। ज्ञानेनैव हि संसार विनाशो नैव कर्मणा। श्रोत्रियं ब्रह्मनिष्ठं स्वगुरुं गच्छेद्यथा विदे। गुरुस्तस्मै परां विद्यां दद्याद् ब्रह्मात्मबोधिने। गुहायां निहितं साक्षाद्दक्षरं वेदचिन्नरः। छित्त्वा विद्यामहाग्रन्थिं शिवं गच्छेत् सनातनं। तदेतदमृतं सत्यं तद्बोधव्यं मुमुक्षिभिः। धनुस्तारं शरोयात्मा ब्रह्म तल्लक्ष्यमुच्यते। अप्रमत्तेन विद्धव्यं शरवत्तन्मयो भवेत्। लक्ष्यं सर्वगतं चैव शरः सर्वागतो मुखः। वेद्दा सर्वगतश्चैव शिवलक्ष्यं न संशयः। न तत्र चन्द्रार्कवपुः प्रकाशते न वान्तिः वातः सकला देवताश्च।
स एष देवः कृतभावभूतः स्वयं विशुद्धो विरजः प्रकाशते द्वौ सुपर्णौ शरीरेऽस्मिन् जीवे साक्ष्यौ सह स्थितौ तयोर्जीवः फलं भुङ्क्ते कर्मणो न महेश्वरः केवलं साक्षिरूपेण विना भोगं महेश्वरः प्रकाशते स्वयं वेदः कल्पितो मायया तयोः घटाकाशमठाकाशौ यथाकाशप्रभेदतः कल्पितौ परमौ जीव शिवरूपेण कल्पितौ तत्त्ववश्च शिव साक्षात् चिज्जीवश्च स्वतः सदा चिच्चिदाकारतो भिन्ना न भिन्ना चित्त्वहानितः चितश्चिन्ना चिदाकारात् विद्यते जडरूपतः विद्यते चिज्जडो वेदश्चिदेका सर्वदा खलु तर्कतश्च प्रमाणाच्च चिदेकत्वव्यवस्थितेः चिदेकत्वपरिज्ञाने न शोचते न मय्यते अद्वैतं परमानन्दं शिवं याते तु कैवलम् अधिष्ठानं समस्तस्य जगतः सत्यचिद्दनम् अहमस्मीति निश्चित्य वीतशोको भवेन्मुनिः स्वशरीरे स्वयं ज्योतिः स्वरूपं सर्वसाक्षिणं क्षीणदोषः प्रपश्यन्ते नेतरे मायया वृतः एवं रूपपरिज्ञानं यस्यास्ति परयोगिनः कुत्रचिद्गमनं नास्ति तस्य पूर्णस्वरूपिणः आकाशमेकं सम्पूर्णं कुत्रचिन्नैव गच्छते तद्वत् स्वात्मपरिज्ञाने कुत्रचिन्नैव गच्छते स यो ह वै तत्परमं ब्रह्म यो वेद वै मुनिः ब्रह्मैव भवति स्वस्थः सच्चिदानन्दमात्रिकः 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 इत्युपनिषत् ॐ सहनानव ॐ सहना भवतु सहना भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 इति रुद्रहृदयोपनिषत् सम्पूर्णा।